न तातो न माता न बन्धुर्न दाता न पुत्रो न पुत्री न भर्त्यो न भर्षा न जाया न विद्वा न वृत्तिर्ममैव गतिस्वं गतिस्वं तुमेका भवानी भवादावपारे महादुःखभिरु प्रकामी प्रलोभी प्रमत्त कुसंसारपाश प्रबंध सदाहं गतिष्वं गतिष्वं तुमेका भवानी न जानामि दानं न च ध्यानयोगं न जानामि तन्त्रं न च न जानामि पूजा न च न्यासयोगं गतिस्वं त्वमेका भवानी न जानामि पुण्यं न जानामि तीर्थ न जानामि मुक्तिं लयं वा कदाचित् न जानामि भक्तिं व्रतं वापि मात गतिस्वं गतिस्वं त्वमेका भवानी कुकर्मी कुसंगी कुबुद्धि कुदास कुलाचारहीन कदाचारलीना कुदृष्टिकुवाक्यप्रबन्ध सदाहं गतेष्वं गतिस्वं त्वमेका भवानी रजेशं रमेशं महेशं सुरेशं दिनेशं निशीथेश्वरं वा कदाचित् न जानामि चान्यत् सदाहं शरणे गतिस्वं गतिस्वं त्वमेका भवानी विवादे विषादे प्रमादे प्रवासे जले चानले पर्वते मध्ये अरण्ये शरण्ये सदा मा प्रपाहि गतिस्वं गतिस्वं का भवानी अनाथो दरिद्रो युक्तो, महाखेन दीनसदा यकत्र विपत् प्रविष्ट प्रन सदा गतिस्व गति भवानी गतिस्व गति का भवानी इति श्री श्रीमत्डूराचार्य विरचित श्रीभवनाष्टक संपूर्ण